वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृतनाम संवत्सरस्य माघबहुल अमावास्यायाः सोमवासरस्य तदनु त्रयोविंशत्युत्तर द्विसहस्रतम वर्षस्य फिब्रवरी विंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम्। वार्ता संपादकः सामल मोहनः। वार्ता प्रवाचकः अम्बालं पार्थसारथिः। अद्यतन वार्ताः। चिलीदेशस्य वैज्ञानिकाः ह्यः भूमितः सार्धैक कोटि कांतिवर्षाणां दूरे स्थिते द्वे न्यूट्रॉन नक्षत्रे परस्परं घटयित्वा शक्तिमत् कृष्णबिलमिव अवतरिष्यतः इत्येवं यूरोपियन सदरन ऑब्जर्वेटरी महादुर्भिण्य अभिज्ञाय आश्चर्यम् अनुभूतवन्तः आसन्। भारतस्य प्रधानी श्रीमान् नरेन्द्र मोदी महोदयः ह्यः छत्रपति शिवाजी महाराजस्य जन्मदिवसस्य अवसरे तस्य संस्मरणं कृत्वा भाषणं कुर्वन् त्रिंशतधिक षट्शतोत्तर एकसहस्रतमे वर्षे जन्म प्राप्तवान्। शिवाजी महाराजः शौर्याय सैनिक मेधोशक्त्यै उत्तम नायकत्वाय च चिह्नमस्ति। तस्य धैर्य साहसानि सुपरिपालनञ्च अस्मभ्यं सर्वदा प्रेरणां यच्छन्ति इत्येवं सूचितवान्। महाशिवरात्रि पर्वदिवसस्य अवसरे ह्यः मध्यप्रदेशस्य उज्जयिन्यां क्षिप्रा नदीं उभयतः विंशतिसहस्र कार्यकर्तारः मिलित्वा नवविंशत्यधिक द्विशतोत्तर द्व्यशीतिसहस्राधिक अष्टादशलक्ष दीपान् ज्वालयित्वा गिन्नीस् पुस्तके विशेषस्थानं प्राप्तवन्तः आसन्। गुजरात राज्यस्य अगोल ग्रामस्य पूर्व ग्रामाधिकारिणः भागिनेयस्य विवाहे वरस्य गृहजनाः स्वस्य गृहभवनस्य उपरिष्ठात् प्रायः पञ्चाशत् लक्ष रूप्यकाणां पञ्चशत धनपत्रकाणि क्षिप्तवन्तः आसन्। प्रजाः आनन्देन धनपत्रकाणि स्वीकृतवन्तः। प्रमुख तेलुगु चित्राभिनेता नंदी पुरस्कार ग्रहीतः तारकरत्न महोदयः परह्यः रात्रौ हृद्रोगेण दिवंगतः आसीत्। अस्मिन् अवसरे चलचित्राभिनेतारः विविध राजनैतिक नायकाः च अस्मै श्रद्धांजलिं प्रकटितवन्तः। एषः महोदयः त्र्यशीत्यधिक नवशतोत्तर एकसहस्रतम वर्षस्य फिब्रवरी द्वाविंशतितमे दिनांके तेलंगाणायाः भाग्यनगरे जन्म प्राप्य एकविंशति प्रमुख तेलुगु चलचित्रेषु नटितवानासीत्। तेलंगाणायाः महबूबाबाद सर्वकारीय वैद्यालयः केवलं चतुर्विंशति घंटासु एव नवदश प्रसवानि तेषु पञ्चदश सामान्य प्रसवानि च कारयित्वा राज्ये विशेष ख्यातिं प्राप्तवान्। अस्मिन् अवसरे मंत्री हरीश राव महोदयः अस्य वैद्यालयस्य वैद्यान् भूरि प्रशंसितवान् आसीत् इति वार्ताः। अद्यतनं सुभाषितम्। प्रयाणकाले च गृहप्रवेशे विवाहकालेऽपि च दक्षिणाङ्घ्रिं कृत्वा अग्रशत्रु पुरप्रवेशे वामं निदध्वात् पुरतो नृपालः। भावः महाराजः प्रयाणकाले गृहप्रवेशसमये विवाहसमये च स्वस्य दक्षिणपादम् अग्रे स्थापयेत्, किन्तु शत्रुनगरस्य प्रवेशकाले तु वामपादम् अग्रे स्थापयेत् इति।